श्रीपितृदेवाय नमः। व्यासकृतां पितृस्तोत्रम् जाबालिर्वाच गुरुन् वद महाभाग वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुताम्। जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोद्दितम्। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम्। ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमने सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानं तपोहोम जपादि यस्य दर्शनम्। महागुरुश गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम्। अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। गुरुन् वद महाभाग वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां
तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रम् विष्णवे ब्रह्मणोद्दिताम् नाविपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परारशमणे सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात्
पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवम् कुर्वन्नेवावशीदति यन्नातु पितरम् यस्तु कियत्पुण्यम् चकारयेत् स तत्पुण्यफलम् कोटि गुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोद्दिताम् नाविपद्मोद्भवो येन तुष्टाव पितरम् शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परारशमणे सुखाय सुखदाय च दुर्लभम् मानसमिदम् येन लब्धम् मया वपुः सम्भावनीयम् धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः इदम् स्तोत्रम् पितुः पुण्यम् यः पठेत् प्रियतो नरः प्रत्यहम् प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभम् किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरम् सुतः सध्रुवम् प्रविधायैव प्रायश्चित्तम् सुखी भवेत् पितुः प्रीतिकरो नित्यम् सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यम् च कस्मात् किम् फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनाम् तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमम् तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषाम् पितरम् चानुतप्ययः अनुतापः पितुस्तीव्रम् विषम् दहति यम् सुताम् जपादिविफलम् तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवम् कुर्वन्नेवावशीदति यन्नातु पितरम् यस्तु कियत्पुण्यम् चकारयेत् स तत्पुण्यफलम् कोटि गुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोद्दिताम् नाविपद्मोद्भवो येन तुष्टाव पितरम् शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने
सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमने सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यश दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादि विफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोद्दितम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधशमने सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यश दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं
यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोद्दिताम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परारशमणे सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपो होम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान्
ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रम् विष्णवे ब्रह्मणोद्दितम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परारशमणे सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यश दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः
स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोद्दितम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराधशमणे सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रं
विष्णवे ब्रह्मणोद्दिताम् नाविपद्मोद्भवो येन तुष्टावपितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराधशमणे सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनाम् तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुताम् जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोद्दिताम् नाविपद्मोद्भवो येन तुष्टावपितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा पराधशमणे सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे
तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः। इदं स्तोत्रम् पितुः पुण्यम् यः पठेत् प्रियतु नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठस्य भ्राता ज्येष्ठा निजश्वशा। पितुः श्वशा जनन्याश्च श्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनाम् तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुताम्। जपादिविफलं तत्र दग्धक्षिप्त्युक्तबीजवात्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनानुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोद्दितम्। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। सदापराधशमने सुखाय सुखदाय च दुर्लभं मानसमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः। इदं स्तोत्रम् पितुः पुण्यम् यः पठेत् प्रियतु नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रेसितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छिताम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः
सध्रुवम् प्रविधायैव प्रायश्चित्तम् सुखी भवेत्। पितुः प्रीतिकरो नित्याम् सर्वकर्माण्यथार्हति।